महाभारतम् श्रीकृष्णदौत्यम् हस्तिनापुरे श्रीकृष्णस्य आगमनवार्ता सर्वत्र प्रसृता। धृतराष्ट्रः एतां वार्तां श्रुत्वा भीमं, द्रोणं, विदुरं, सञ्जयं, दुर्योधनं च आनाय्य उक्तवान्, अद्य हस्तिनापुरं प्रति श्रीकृष्णः आगच्छन् अस्ति। तस्य स्वागतार्थं तोरणमालादिभिः नगरस्य द्वाराणि मार्गाः च सम्यक् अलङ्करणीयाः। व्यवस्थायां कोऽपि लोपः न भवेत् इति। धृतराष्ट्रस्य आदेशानुसारं दुर्योधनः हस्तिनापुरस्य सर्वेषाम् अपि मार्गाणाम् अलङ्कारं कारितवान्। तावदेव न, वृकस्थलपर्यन्तम् अपि मार्गाः अलङ्कृताः, सर्वत्र तोरणानि निर्मितानि, पताकाश्च स्थापिताः। श्रीकृष्णः एतादृशम् अलङ्करणं कटाक्षेण अपि अपश्यन् हस्तिनापुरं प्रविष्टवान्। तं स्वागतीकर्तुं भीष्मद्रोणादिभिः सह धृतराष्ट्रपुत्राः आगतवन्तः। दुर्योधनः तत्र उपस्थितः न आसीत्। श्रीकृष्णः धृतराष्ट्रभवनस्य पुरतः स्वरथं स्थगयित्वा रथात् अवतीर्णः साक्षात् राजसभां प्रविष्टः च। कृष्णस्य आगमनं दृष्ट्वा धृतराष्ट्रः अन्ये राजानश्च आदरेण उत्थितवन्तः। कृष्णः आदौ धृतराष्ट्रस्य भीष्मस्य च योगक्षेमं विचारितवान्। ततः वयोनुगुणं सर्वेषां राज्ञां कुशलं पृष्टवान्। धृतराष्ट्रः श्रीकृष्णं स्वर्णसिंहासने उपवेशितवान्। श्रीकृष्णः तस्य आतिथ्यं स्वीकृत्य किञ्चित् कालं वार्तालापं कृत्वा विदुरस्य गृहम् उद्दिश्य गतवान्। तस्मिन् एव दिने अपराह्णे कुन्ती कृष्णसमीपम् आगता। सा कृष्णं प्रीत्या आलिङ्ग्य पुत्राणां कुशलं पृष्ट्वा उक्तवती, कृष्ण, मम पुत्राः माम् एकाकिनीम् अत्र परित्यज्य गताः। पितृविहीनाः पुत्राः मया कष्टेन पोषिताः। न जाने ते अरण्ये कियत् कष्टम् अनुभूतवन्तः इति। धर्मराजादयः कुशलिनः खलु? कोमलाङ्गी द्रौपदी अपि किं कुशलिनी? ते कदा वा मया दृश्येरन्? भवती स्थिते अपि धर्मपराणां तेषां का एषा दुर्दशा इति। श्रीकृष्णः तां सान्त्वयन् उक्तवान्, अलं धैर्यच्युत्या। अचिरात् एव भवत्याः पुत्राः राज्याधिकारं प्राप्स्यन्ति। कतिचन दिनानि धैर्येण सोढव्यानि इति। कुन्त्याः अनुज्ञां प्राप्य कृष्णः दुर्योधनं द्रष्टुं गतवान्। दुर्योधनस्य भवनम् अलका इव वैभवोपेतम् आसीत्। रत्नखचिते उन्नतसिंहासने गर्वेण उपविष्टः आसीत् दुर्योधनः। दुःशासन, शकुनी, कर्णादयः तस्य पार्श्वे उपविष्टाः आसन्। उपस्थितं श्रीकृष्णं दृष्ट्वा सर्वे उत्थिताः। दुर्योधनः श्रीकृष्णं विशिष्टे आसने उपवेशितवान्। कृष्णः सर्वेषां कुशलं विचारितवान्। दुर्योधनः सानुरोधं प्रार्थितवान् यत् अद्य रात्रौ अत्रैव भोजनं कृत्वा विश्रान्तिः स्वीकरणीया इति। किन्तु कृष्णः अत्र असम्मतिं दर्शितवान्। तदा दुर्योधनः उक्तवान्, भवान् निष्पक्षपातदृष्ट्या व्यवहरन् कौरवपाण्डवपक्षयोः साहाय्यं कुर्वन् अस्ति। अतः कृतज्ञताभावेन प्रेरितः अहं निवेदयन् अस्मि यत् अद्य अत्रैव स्थित्वा अस्माकम् आतिथ्यं स्वीकरणीयम् इति। तथापि किमर्थं भवान् अस्माकं प्रार्थनां निराकरोति इति। अहं दूतः सन् अत्र उपस्थितः अस्मि। यावत् मम मनोरथः पूर्णः न भवति तावत् भवतः अथितस्य स्वीकारः औचित्यं न आवहति। अतः मया निराकृतिः दर्शिता इति उत्तरं दत्तवान् श्रीकृष्णः। आगमनोद्देशस्य पूर्त्यर्थं भवान् यथाशक्ति प्रयत्नं करोतु नाम। स च अन्यः विषयः, भवान् हस्तिनापुरम् आगतः अस्ति।
अत्र उपस्थितेन भवता अस्माकम् आतिथ्यं स्वीकरणीयम् एव इति सानुरोधं पुनः उक्तवान् दुर्योधनः। तदा श्रीकृष्णः हसन् उक्तवान्, ये प्रेम्णा व्यवहरन्ति, ये वा विपत्तौ सन्ति, तैः सह भोजनं क्रियते चेत् विशेषानन्दः स्यात्। अस्मद्विषये भवतः प्रीतिः अल्पापि नास्ति। पाण्डवानां विषये अकारणद्वेषः भवतः। तान् शत्रून् भावयति भवान्। ते तु धर्ममार्गनिरताः। तेषां धर्माचरणविषये न कोऽपि दोषं दर्शितवान् अद्यावधि। अतः ते मम प्रियाः। तेषां विषये न्याय्यः व्यवहारः नास्ति भवतः। तेषु शत्रुता दर्शिता चेत् मयि अपि शत्रुता दर्शिता इव। एतादृशे अवसरे भोजनार्थं निमन्त्रणम् एव सर्वथा अनुचितम् इति। एतावत् उक्त्वा श्रीकृष्णः ततः उत्थाय विदुरस्य गृहं प्रति प्रस्थितवान्। भोजनानन्तरं विदुरः श्रीकृष्णम् उक्तवान्, कृष्ण, भवान् अत्र उपस्थितः यत् तत् उचितं न जातम् इति भाति मम। दुर्योधनः कर्तव्यं मौल्यानि च विस्मृत्य युद्धैकासक्तः जातः अस्ति। कर्णः सातोपं वदति यत् अहम् एकः एव पाण्डवान् पराजयिष्यामि इति। स तु शान्तेः विरोधी एव। कर्णे विश्वस्य दुर्योधनः शान्तिपक्षे अनासक्तिं दर्शयति। अन्यच्च तस्य सैन्यबलम् अपि सुमहत्। तस्य पक्षस्य बहवः राजानः भवतः पूर्वशत्रवः एव। अतः ते अपि भवतः प्रस्तावस्य तिरस्करणे एव विशेषरुचिं दर्शयन्ति। भवतः शक्तौ अस्ति मम पूर्णः विश्वासः। तथापि तेषां समक्षं भवतः आगमनम् एव वरम् इति मम तु भाति इति। तदा कृष्णः उक्तवान्, विदुर, मित्रोचितं वचनम् उक्तं भवता। भवता यथा तर्कितं तथैव सम्भविष्यति अपि। तथापि मौनेन मम स्थितिः सर्वथा अशोभावः। उभयोः पक्षयोः सर्वनाशः यथा न भवेत् तथा कर्तुं मया सर्वविधाः अपि प्रयासाः करणीयाः एव। यदि एवं मया न क्रियेत तर्हि जनाः मयि दोषम् आरोपयेयुः यत् उभयपक्षीयाः अपि विनाशाग्नौ पातिताः इति। कौरवसभाम् अपि गमनात् अपायः सम्भवेत् इति तु भवतः आतङ्कः। तद्विषये अलं चिन्तया आत्मरक्षणे अहं नितरां समर्थः अस्मि इति। तस्यां रात्रौ श्रीकृष्णः विदुरस्य गृहे एव शयनं कृतवान्। अनन्तरदिने प्रातः राजसभां गन्तुं सः यावत् रथसमीपं गतवान् तावता धृतराष्ट्रेण प्रेषितौ शकुनिदुर्योधनौ तत्र उपस्थितौ। तौ अनुसृत्य बहवः राजानः गजम् अश्वं वा आरुह्य तत्र उपस्थिताः आसन्। तैः समेतः श्रीकृष्णः ततः प्रस्थितवान्। तेषां मध्ये रथे विराजमानः राजमार्गे गच्छन् श्रीकृष्णः आकाशे ताराणां मध्ये स्थितः चन्द्रः इव विशेषतः आशोभत। तं द्रष्टुं मार्गम् उभयतः आबालवृद्धं सर्वे उपस्थिताः आसन्। धृतराष्ट्रस्य राजसभायाः मुख्यद्वारस्य समीपे श्रीकृष्णस्य सूचनायाः अनुगुणं सारथिः दारुकः रथं स्थगितवान्। सात्यकी विदुराभ्यां सह कृष्णः राजसभां प्रविष्टवान्। सर्वे सभासदः उत्थाय कृष्णस्य स्वागतं कृतवन्तः। उचिते आसने कृष्णः उपवेशितः। तस्य पार्श्वद्वये विदुरः सात्यकिः च उपविष्टवन्तौ। सभायां क्षणकालं मौनं प्रसृतम्। श्रीकृष्णे सर्वेषां दृष्टिः संलग्ना आसीत्। श्रीकृष्णः सर्वान् राज्ञः सकृत् दृष्टवान्। अनन्तरं सः धृतराष्ट्रम् उद्दिश्य उक्तवान्, यद्यपि कौरवपक्षे पाण्डवपक्षे च युद्धसन्नाहः प्रचलन् अस्ति, तथापि पाण्डवप्रतिनिधित्वेन अहं शान्तिप्रस्तावम् उपस्थापयितुम्
उपस्थितः अस्मि। पाण्डवाः यद्यपि अद्य शान्तिपक्षस्य समर्थकाः नासन्ति, तथापि युद्धस्य दुष्परिणामान् निवेद्य तान् शान्तिस्वीकारे सहमतान् कर्तुं शक्नुयाम्। सर्वेषु राजवंशेषु कुरुवंशः श्रेष्ठः, तस्मिन् भवान् एव शीर्षायते। यदि युद्धं सम्भवेत् तर्हि कुरुवंशस्य सर्वेषां राजवंशानां च विनाशः सम्भविष्यति। तदा भवतः नाम कलङ्कितं भविष्यति। भवतः पुत्राः तु सर्वान् धर्मनियमान् भञ्जितवन्तः। पाण्डवानां विषये तैः अमानवीयः व्यवहारः अनुष्ठितः। यदि युद्धरूपम् अनिष्टम् अग्रे आपतेत् तर्हि तत्र कारणभूताः भवन्ति कौरवाः एव। तान् सन्मार्गम् उपदेष्टुम् अस्ति भवतः अर्हता। तान् निरोद्धुम् अस्ति भवतः अधिकारः। तान् निग्रहीतुम् अस्ति भवतः सामर्थ्यम्। न्याय्ये मार्गे तेषां स्थापनं भवतः धर्मः। भवान् तेषां पिता साम्राट् च अस्ति। तेषां हितस्य चिन्तनं भवतः कर्तव्यम्। युद्धे पाण्डवान् कोऽपि जेतुं न शक्नोति। ते अजेयाः। यदि शान्तिः सर्वथा असाध्या तर्हि सन्धिः वा वरं स्यात्। यावत् पाण्डवाः भवद्भिः सह भवन्ति तावत् भवतां शासनं निष्कटङ्कं भविष्यति। यदि युद्धं भवेत् तर्हि भवतां न कोऽपि लाभः। युद्धे सर्वे राजानः कस्यचित् पक्षस्य समर्थनं कृत्वा भागं गृह्णीयुः एव। अन्ते युद्धज्वालायां शलभाः इव मृताः भवन्ति ते। एतादृशः घोरः विनाशः भवता निवारयितुं शक्यः। भवान् स्वपुत्रान् सन्मार्गे आनयतु। अहं पाण्डवानां कोपं शमयिष्यामि। उभयविधप्रयत्नतः युद्धं यदि निवारितं भवेत् तर्हि शान्तिः भवेत् लोके। अन्यच्च पाण्डवाः पितृविहीनाः। भवान् एव तेषां पिता इव। सङ्कटकाले ते कं वा शरणं गच्छेयुः। ते अपि भवद्वंशसम्बन्धिनः एव। भवद्विषये भवत्पुत्रविषये वा तैः को वा प्रमादः कृतः। धर्मराजः सरलहृदयः इति भवान् अपि जानाति एव। लाक्षागृहे दाहः कृतः चेदपि सः भवत्समीपम् आगतः। इन्द्रप्रस्थं प्रति भवता प्रेषितः सः विना प्रतिवचनं गतवान्। शकुनिः तं वञ्चितवान्, तथापि सः भवतः वचनं पालयन् वनवासं कृतवान्। एवं स्थिते अपि तस्य विषये अन्यायाचरणं किं शोभते। अन्ते अहं कौरवपाण्डवानां हितं मनसि निधाय एतां सभाम् अभियाचामि यत् पाण्डवाः परम्पराप्राप्तं राज्यं धर्ममार्गेण यथा प्राप्नुयुः तथा कर्तुं सहकुर्वन्तः भवन्तः कुरुवंशस्य अन्यराजवंशानां च सर्वनाशनं निवारयन्तु इति। अत्र उपस्थिताः सर्वे राजानः परस्परद्वेषासूयादिकं कोपशत्रुतादिकं च परित्यज्य प्रजानां हितं मनसि निधाय राज्यपालने मतिं कुर्युः इति मम अपेक्षा। द्वेषः विवेकबोधनेन उपशमनीयः, न तु कोपवचनैः अभिवर्धनीयः। अस्माकं सर्वेषाम् उपस्थितौ अन्यायव्यवहारः यदि सम्भवेत् तर्हि तज्जनितं पापम् अस्मान् सर्वान् दहेत् एव। अहं पूर्वापरं समग्रं मनसि निधाय साम्राज्यं तत्सभां च एतत् सर्वं वदन् अस्मि। सम्यक् विचिन्त्य यथा योग्यं निर्णयं कर्तुम् अर्हन्ति भवन्तः। एतावत् उक्त्वा श्रीकृष्णः मौनम् आश्रितवान्। समग्रा सभा अपि किञ्चित्कालं मौनेन स्थितवती। किञ्चित्कालानन्तरं परशुरामः उत्थाय धृतराष्ट्रम् उद्दिश्य महाराज, एतस्मिन् अवसरे अहं प्राचीनकालस्य घटनां स्मारयन् किञ्चित् वक्तुम् इच्छामि। पूर्वं दम्भोद्भवः नाम राजा आसीत्। स्वपराक्रमविषये तस्य महान् गर्वः। सः प्रतिदिनं दर्पः प्रदर्शयन् राजसभायां पृच्छति स्म।
मत्तः अपि श्रेष्ठः योद्धा एतस्मिन् प्रपञ्चे कः अस्ति इति। ऋषिमुनयः तं बोधितवन्तः यत् अत्यात्मविश्वासः घातकः भवेत् इति। तथापि राजा विवेकं न प्राप्तवान्। अन्ते ऋषयः तम् उक्तवन्तः, गन्धमादनपर्वते स्थितौ उभौ मुनिवरौ महायोद्धत्वेन ख्यातौ इति। दम्भोद्भवः सेनया सह गन्धमादनपर्वतं गतवान्। तौ मुनिवरौ तं स्वागतीकृत्य उक्तवन्तौ, अत्र विश्रान्तिं स्वीकृत्य अस्माकम् आतिथ्यं गृहीतव्यम् इति। तदा दम्भोद्भवः गर्वेण एव उक्तवान्, युद्धम् एव अस्माकम् आतिथ्यम् इति। तच्छ्रुत्वा तौ तपस्विनौ उक्तवन्तौ, एषा तपोभूमिः, युद्धम् अत्र न करणीयम् इति। भवन्तौ भीरुपुरुषौ, अतः एव युद्धं निवारयितुम् एवं वदतः इति उक्तवान् दम्भोद्भवः। एतत् श्रुत्वा किञ्चिदिव क्रुद्धः एकः तपस्वी एकं कुशम् उत्पाट्य अभिमन्त्र्य दम्भोद्भवस्य सेनायाः उपरि क्षिप्तवान्। एतस्य परिणामतः सेना निद्रामग्ना जाता। एतत् दृष्टवतः दम्भोद्भवस्य गर्वः अपगतः। सः तपस्विनौ साष्टाङ्गं नमस्कृत्य क्षमां याचितवान्। व्यर्थप्रलापं परित्यज्य प्रजाहितकार्येषु भवान् निरतः भवतु, तेनैव कीर्तिः प्राप्यते इति उक्त्वा सः तपस्वी नेत्रे निमील्य ध्याने मग्नः जातः। तौ तपस्विनौ एव नरनारायणौ, यः कुशं क्षिप्त्वा सेनां परास्तां कृतवान् सः नरः, अपरश्च नारायणः। तौ एव एतस्मिन् जन्मनि अर्जुनः कृष्णः च भूत्वा जन्म प्राप्तवन्तौ स्तः। अर्जुनः यावत् गाण्डीवं न उन्नयेत् ततः पूर्वम् एव भवान् दम्भं परित्यज्य विवेकेन व्यवहरतु। एतेनैव भवतः भवद्वंशस्य च हितम् इति। एतावत् उक्त्वा परशुरामः मौनम् आश्रितवान्। अनुवर्तते।